प्रभातम मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सरल संस्कृत संभाषण यूट्यूब दृश्य सम्प्रति वार्ताः श्रूयन्ताम् वक् मंडले अधिकारो नास्ति नवदेहले महत्वपूर्णाभिवृद्धो यत् किमपि स्वत्वं वक् स्वत्वम् इति भूषणस्य तन्यन्त्रणे स्वीकरणस्य वक् मंडलीनाम् अनिर्बन्धित अधिकारस्य निर्बन्धनाय केन्द्र सर्वकारः पदं न्यदधात् इति ज्ञायते। सप्ताहेऽस्मिन् सम्पुटसभायाम् एतादृशम् एकस्य परिष्करण विधेयकस्य मण्डनं कृत्वा तस्य संसदि प्रसक्ताधिवेशने अंगीकार प्राप्तो सर्वकारः प्रयत्मानोऽस्ति इति वार्ता सूचयति। एतद्विधेयकं यदि कार्यपथे समायाति तर्हि स्वत्ववशीकरणार्थं वक् मण्डले सर्वकारेण दृढीकरणम् अवश्यं प्राप्नुयात् एव। इस्राएल देशः संग्रामाय सिद्धः। इस्राएल देशः टेल अवीव ईरानादयो मुस्लिम देशाः इस्राएलं नाशयितुं बद्धकङ्कणाः सन्ति इति अल्पगात्रोऽपि इस्राएल देशो युद्धाय सिद्धो विद्यते। अमेरिका देशः इस्राएल रक्षणाय नौकासेनां सज्जीकृत्य प्रेषयिष्यति इति श्रूयते। अनेकानि राष्ट्राणि युद्धप्रदेशं प्रति न गन्तव्यम् इति स्वप्रजाः जागरयन्ति एवं युद्धमेघाः सर्वत्र प्रसरन्ति इति अशुभसूचना। श्रोतारः अग्रे नूतनवार्तां पुनः पठामः। बांग्लादेश हिंसामयी प्रतिभटना ढाका प्रधानमन्त्रिणी शेख हसीना स्वस्थानं त्यजतु इति प्रयाचनां कुर्वाणाः प्रतिभटनाकाराः सर्वत्र अव्यवस्थाम् उदपादयन्। आपणाः अग्निसात् कृताः प्रतिभटनाकारैः। सेनाभटाः आरक्षकाश्च प्रतिभटनाकारान् दमयितुं प्रायतन्त। संघर्षे प्रतिभटनाकाराः आरक्षकाश्च हताः। मृतानां संख्या 90 देशे सर्वत्र सञ्चारनिर्बन्धः सर्वकारेण घोषितः इति परमपि प्रतिभटनाः प्रवर्तन्ते। बांग्लादेशस्य विप्लवं भारत सर्वकारः जागरूकतया परिवीक्षमाणो वर्तते। श्रोतारः अग्रे सरामः। बाह्याकाशे शुभांशु यानम्। नवदेहली अमेरिकायाः बाह्याकाश संस्थायाः नासा सहयोगे भारतं बाह्याकाशयात्रां करिष्यति। तदर्थं यात्रायां भागग्रहणाय भारतयात्रिणोः नामधेयम् इसरो प्राकटयत्। अस्य वर्षस्य अन्ते अन्ताराष्ट्रिये बाह्याकाशनिस्थानके प्रचलिष्यमाणायै यात्रायै इसरो अमेरिकायाः याक्सियोम बाह्याकाश संस्था च संधानपत्रे हस्ताङ्कनम् अकुरुताम्। अत्र भारतेन गणनायकस्य शुभांशु शुक्लः चितो वर्तते। एषः यदि गन्तुं न शक्नुयात् तदा अपरः गणनायकः प्रशान्त नायरः बाह्याकाश यात्रां गमिष्यति। फेब्रुवरी मासे मानवसहित गगनयात्रायै भारत सर्वकारेण 4 चिताः भूत्वा रष्यादेशे प्रशिक्षणं प्राप्नुवन्। श्रोतारः अग्रे सरामः। भारत राष्ट्रपतेः विदेश प्रवासः। नवदेहली राष्ट्रपतेः द्रौपदी मुर्मुवर्या नाडी नामक रिपब्लिक जिम् द्विदिवसीय कार्यालयाय प्राप्तवती। सुवानाडीं प्रति 6-7 दिनांके द्विपक्षीय वार्तां फिजी राष्ट्रपतिना तथा प्रधानमंत्री विल्यमेन सह करिष्यति। फिजियन लोकसभायै फिजी राष्ट्रपतिः भाषणं करिष्यति। गांधी मेमोरियल विद्यालयं सन्दर्शयिष्यति। श्रोतारः अग्रे सरामः। हस्तस्य एव संस्कारः। वयनाड केरलस्य वयनाड मंडले भयानकरीत्या भूपतनं सद्य काले संजातं। तदा पत्नी पुत्री जामाता दौहित्रश्च अदृश्यतां गताः। तदर्थं पिता सर्वत्र अन्वेषण प्रयत्नम् अकरोत्। अन्ते सः चलियात् नद्यां महिलायाः हस्तम् एकं प्राप्नोत्। तत्र अङ्गुलीयकं दृष्ट्वा मम पुत्री हस्तो अयम् इति
शोकाविष्टा पुत्र्याः देह न लब्ध इति कारणेन हस्तस्य एव दहन संस्कारम् अकरोत् श्रोतारः अग्रे चरामि। सम्प्रति वार्ताः समाप्यन्ते, मिलामः पुनः अभिनव वार्ताभिः सह श्वः। तावत् मंगलम भवतु। जयतु संस्कृतम जयतु भारतम। नमः संस्कृत। साथियों, पहली बार आप इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकन बटन ऑन करेंगे। नमो नमः।